जगत्सूते धाता जगत्सूते धाता जगत्सूते धाता हरिरवतिरुद्रः क्षपयते हरिरवतिरुद्रः क्षपयते हरिरवतिरुद्रः क्षपयते तिरस्कुर्वन्ने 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 तत्स्वमपि वपुरीशस्तिरयति तत्स्वमपि वपुरीशस्तिरयति तत्स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं सदा पूर्वः सर्वं सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवः तदिदमनुगृह्णाति च शिवः तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य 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 क्षणचलितयोर्भोर्लतिकयोः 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 जगत्सूते धाता हरिरवतिरुद्रः क्षपयते तिरस्कुर्वन्ने तत्स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयोर्भोर्लतिकयोः।